श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदादेवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनाशनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळं। पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं। वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदादेवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अट। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनाशनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळं पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं। वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदादेवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु। रामः परशुना मम रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनासनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळम् पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदा देवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनासनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळम् पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदा देवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनाशनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळं। पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं। वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदा देवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनाशनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळम्। पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं। वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणम्। दक्षिणं तु गदा देवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनासनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळं पश्यामि भयसन्त्रस्तः पासहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदादेवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयत्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनासनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळं पश्यामि भयसन्त्रस्तः पासहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदा देवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनाशनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळं। पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं। वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदा देवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु। पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनाशनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळं पश्यामि भयसन्त्रस्तः पाशहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं। वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः। श्रीवैष्णवकवचम्। विष्णुर्ममाग्रतः पातु कृष्णो रक्षतु पृष्ठतः। हरिर्मे रक्षतु शिरो हृदयं च जनार्दनः। मनो मम हृषीकेशो जिह्वां रक्षतु केशवः। पातु नेत्रे वासुदेवः श्रोत्रे सङ्कर्षणो विभुः। प्रद्युम्नः पातु मे घ्राणमनिरुद्धस्तु चर्म च। वनमालागलस्यान्तं श्रीवत्सो रक्षताददः। पार्श्वं रक्षतु मे चक्रं वामं दैत्यनिवारणं। दक्षिणं तु गदादेवी सर्वासुरनिवारिणी। उदरं मुसलं पातु पृष्ठं मे पातु लाङ्गलम्। ऊर्ध्वं रक्षतु मे सार्ङ्गं जङ्घे रक्षतु नन्दकः। पार्ष्णी रक्षतु शङ्खश्च पद्मं मे चरणावुभौ। सर्वकार्यार्थसिद्ध्यर्थं पातु मां गरुडः सदा। वराहो रक्षतु जले विषमेषु च वामनः। अटव्यां नरसिंहश्च सर्वतः पातु केशवः। हिरण्यगर्भो भगवान् हिरण्यं मे प्रयच्छतु। साङ्ख्याचारस्तु कपिलो धातु साम्यं करोतु मे। श्वेतद्वीपनिवासी च श्वेतद्वीपं नयध्वजः। सर्वान् सूदयतां शत्रून् मधुकैटभमर्दनः। सदा कर्षतु विष्णुश्च किल्बिषं मम विग्रहात्। हंसो मत्स्यः तथा कूर्मः पातु मां सर्वतो दिशम्। त्रिविक्रमस्तु मे देवः सर्वपापानि कृन्ततु। तथा नारायणो देवो बुद्धिं पालयतां मम। शेषो मे निर्मलं ज्ञानं करोत्वज्ञाननाशनम्। बडबामुखो नाशयतां कल्मषं यत्कृतं मया। पद्भ्यां ददातु परमं सुखं मूर्ध्नि मम प्रभुः। दत्तात्रेयः प्रकुरुतां सपुत्रपशुबान्धवम्। सर्वानरीन्नाशयतु रामः परशुना मम। रक्षोघ्नस्तु दाशरथिः पातु नित्यं महाभुजः। शत्रून् हलेन मे हन्याद्रामो यादवनन्दनः। प्रलम्बकेसि चाणूरपूतनाकंसनासनः। कृष्णस्य यो बालभावः स मे कामान् प्रयच्छतु। अन्धकारतमोघोरं पुरुषं कृष्णपिङ्गळम् पश्यामि भयसन्त्रस्तः पासहस्तमिवान्तकम्। ततोऽहं पुण्डरीकाक्षमच्युतं शरणं गतः। धन्योऽहं निर्भयो नित्यं यस्य मे भगवान् हरिः। ध्यात्वा नारायणं देवं सर्वोपद्रवनाशनं वैष्णवं कवचं बद्ध्वा विचरामि महीतले। अप्रदृश्योऽस्मि भूतानां सर्वदेवमयो ह्यहं। स्मरणाद्देवदेवस्य विष्णोरमिततेजसः।